श्रीगुरुभ्यो नमः। वन्दे वेदान्तदेशिकं। श्रीसुदर्शनाष्टके अष्टमश्लोकः। इतः परं फलश्रुत्या अन्तिमेन नवमेन श्लोकेन स्तोत्रमिदं समाप्तिं गच्छति। अत्र अष्टमोऽयम् उपधाश्लोकः। अत्रापि पुनः षड्भिः शब्दैः येषु सुदर्शनसूरेः सन्ते जय जय इति जयघोषं करोति अन्तिमपादे। भुवननेत्रत्रयीमय सवनतेजस्त्रयीमय निरवध्यस्वादुचिन्मय निखिलशक्ते जगन्मय अमितविश्वक्रियामय शमितविश्वग्भयामय जय जय श्रीसुदर्शना जय जय श्रीसुदर्शना। अत्र पाशरूप आयुधस्य प्रस्तावः अस्मिन् श्लोके वर्तते इति पदशः अर्थान् पश्यामः। भुवननेत्रत्रयीमय, भुवनानि लोकाः, नेत्र क्षि नयनं चक्षुः, त्रयी वेदस्य पर्यायवाची शब्दोऽयं, ऋग्यजुस्सामेति भागत्रयम् अस्य अस्ति इति भावः। वेदः ज्ञानरूपाः वेदाः। अत्र नेत्रसदृशाः कस्मै? भुवनेभ्यः अर्थात् लोकानां ज्ञानरूपवेदसदृशः यः स्वयं सोऽयं सुदर्शनः तस्य सम्बुद्धिः। सवनतेजस्त्रयीमय, सवनं नाम यागः, तस्य तेजस्त्रयी, तेजः अग्निः, त्रयी त्रिविध अग्निः, गार्हपत्य आहवनीय दाक्षिणाः इति त्रिविधाः अग्निरूपाः, तेषां तेजः यस्मिन् इति अस्य सवनतेजस्त्रयीमय इति शब्दस्य भावः। निरवधिस्वादुचिन्मय, अवधिः नाम सीमा, परिधिः। निरवधिः यस्य सीमैव नास्ति, असीमः इति। स्वादु, स्वादु नाम भोग्यं। चित् ज्ञानं, तन्मय तद्रूप इति। निखिलशक्ते जगन्मय, निखिलाः सर्वे, शक्तिः वासुदेवस्य संकर्षण प्रद्युम्न अनिरुद्धात्मक व्यूहभूतस्य शक्तिः यद्वा श्रीवाण्यादि देवीरूपशक्तिभूतानां जगन्मय तद्रूप। अमितविश्वक्रियामय, अमिताः असङ्ख्याकाः अनेकाः विश्वक्रियाः वैश्विकव्यापाराः यस्य तादृशः। शमितविश्वग्भयामय, शमिताः नाशिताः अथवा शान्ताः। विश्वग्भयः नाम संसारभीतिः, यद्वा विश्वाः सकलविधाः भयाः येन सह तस्य सम्बुद्धिः। एवं तात्पर्यमत्र, हे लोकानां चक्षुभूत वेदसदृश, हे यागान्तर्गत त्रिविधाग्नितेजोरूप, हे समस्तशक्तीनां जगद्रूप, हे सकलविधसंसारदुःख अथवा भयविनाशक, हे समग्र लोकव्यापारमय, हे सुदर्शन, जयोस्तु ते इति अस्य श्लोकस्य फलितार्थः। निगमान्तमहादेशिकाय नमः। भुवननेत्रत्रयीमय सवनतेजस्त्रयीमय निरवध्यस्वादुचिन्मय निखिलशक्ते जगन्मय अमितविश्वक्रियामय शमितविश्वग्भयामय जय जय श्रीसुदर्शना जय जय श्रीसुदर्शना। भुवननेत्रत्रयीमय सवनतेजस्त्रयीमय निरवध्यस्वादुचिन्मय निखिलशक्ते जगन्मय अमितविश्वक्रियामय शमितविश्वग्भयामय जय जय श्रीसुदर्शना जय जय श्रीसुदर्शना।